नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र रश्मि आदौ प्रमुखवार्ताः। वरिष्ठः परिस्थितिशास्त्रज्ञः डॉक्टर माधव गाड्गिल पञ्चत्वमुपगतः। भारतं पद्मभूषणेन समादृतः शस्त्रकारः आसीत्। देहान्त्यं वार्धक्यसहजैः रोगैः जातं भौतिकसंस्कारम् अद्य सायंकाले। कलोत्सववेदिकायां कमलपुष्पाय विवेचनमिति आरोपणं। पुष्पाणां नाम्नि सज्जीकृतासु वेदिकानां नामेषु तामरस्य नाम नास्ति। देशीयपुष्पोपरि प्रवृत्तविगणनायां तूष्णीं पालयति शिक्षाक्षेत्रं। CPM अधीनतया भवति विगणना इति आक्षेपः। केन्द्रसाहाय्यं निराकृत्य केरला सर्वकारः। नबार्ड द्वारा अनुमितप्रणिवि स्वीकरणे गुरुतर अलम्भावः। 900 कोटि रूप्यकाणां प्रणिव्यां 15,200 कोटि रूप्यकाणि स्वीकृतानि, विनष्टं कृतानि 85,600 कोटि रूप्यकाणि। वार्ताः विस्तरेण। US मिनिपोलिसे इमिग्रेशन उद्योगस्थानां शस्त्रप्रयोगे युवती मृता अभवत्। US पौरत्वं वर्तमान रेनी निकोल डुगुड नामक 37-वर्षीया आसीत् मृत्युम् उपगता। परिशोधनावेलायाम् उद्योगस्थान् प्रति कार्यानं चालयत् इत्यतः शस्त्रप्रयोगम् अकरोत् इत्यस्ति उद्योगस्थानां विशदीकरणम्। द्विसहस्राधिकाः कस्टम्स् एन्फोर्स्मेण्ट् उद्योगस्थाः मिनिपोलिसे विन्यसिताः सन्ति। एते परिशोधनं कुर्वन् वेलायाम् आसीत् युवती भूषुण्डिना मारिता जाता। US पौरत्वं वर्तमान रेनी निकोल गुड नामक 37-वर्षीया आसीत् मृता। उद्योगस्थान् प्रति कार्यानं चालितं युवतीम् आत्मरक्षार्थं भूषुण्डिं प्रयोगयत् इत्यस्ति इमिग्रेशन एण्ड कस्टम्स् एन्फोर्स्मेण्ट् विशदयति। किन्तु मिनिपोलिस् मेयर् इमिग्रेशन उद्योगस्थानां वादं निराकृतः। अधिनिवेशकाराणां परिशोधनार्थं 2,000-मिताः उद्योगस्थाः मेखलायां नियुक्ताः सन्ति। एते नगरं परित्यजेत इति मेयर् जेकब फ्रे आवश्यम् उन्नायत। वार्तादलं जनम्। केन्द्रसर्वकारीय प्रणिविस्वीकरणे अलम्भावं प्रकटयन् राज्यसर्वकाराय पत्रं प्रैषयत् नबार्ड। आर्थिकवर्षसमाप्तिकाले केरला सर्वकारस्य अलम्भावेन विनष्टा जाता 85,600 कोटि रूप्यकाणि। केरलराज्ये विविधक्षेत्राणां पद्धतिसञ्चालनाय अनुमित 900 कोटि रूप्यकाणां प्रणिव्यां केवलं 15,200 कोटि रूप्यकाणि स्वायत्तीकरोत् केरलम्। राज्यस्य विभिन्नक्षेत्रेभ्यः विभिन्नपद्धतीनां सञ्चालनाय केन्द्रसर्वकारेण अनुमितप्रणिवि निष्फला जाता। आर्थिकप्रणिविनियोगे अलम्भावं कृताय राज्यसर्वकाराय पत्रं प्रैषयत् केन्द्रसर्वकारः। नबार्ड द्वारा अनुमित 900 कोटि रूप्यकेषु 85,600 कोटिश रूप्यकाणि विभिन्नक्षेत्राणि निराकृताः सन्ति। प्रणिवि शीघ्रं न सक्योरोति चेत् व्यर्थं भवतीति नबार्ड चीफ जनरल मैनेजर धनक्षेत्राय पूर्वसूचना अदात्। किन्तु सूचनेयं निराकरोति राज्यसर्वकारः। विषयं सम्बन्ध्य प्रक्रमाः पूर्तीकुर्यात् इति क्षेत्रीय अधिकारिभ्यः आर्थिकक्षेत्रस्य अडीशनल चीफ सेक्रेटरी पत्रमदात्। किन्तु राज्यसर्वकारस्य पद्धतिसञ्चालनस्य मन्दगत्या 85,600 कोटिश रूप्यकाणि स्वीकर्तुं न शक्यते इति सूचनाः प्रकाशिताः। वनक्षेत्रस्य रापिड् रेस्पोन्स् यूनिट् रूपीकरणं, कृषिक्षेत्रस्य सौरोर्जसिञ्चनयन्त्राणां वितरणं, कर्षणक्षेत्रेषु जलसेचनं, कुल्यानां नवीकरणं, व्रीहिक्षेत्राणां वापीनां च पुनरुद्धारणं, सामूहिकनीतिक्षेत्रस्य विविधपद्धत्यः, 12 जनपदेषु स्मार्ट् कृषिभवनानां संस्थापना, मनुष्य वन्यजीवि संघर्षनिवारणाय पद्धतीनां सञ्चालनम् इत्येतेभ्यः नबार्ड प्रणिविं प्रकल्पयत्। अनेन साकं मालिन्यसंस्करणपद्धत्यै तद्देशक्षेत्रेभ्यः प्रणिविप्रदानं च विज्ञापयत्। पद्धत्यः पूर्तीकृत्य देयकसमर्पणं डिसेम्बर् 21 दिनाङ्के करणीयम् आसीत्। देयकानां समर्पणे प्रवृत्त अलम्भावहेतुना केन्द्रप्रणिविनियोगे राज्यसर्वकारीय अलम्भावः स्पष्टं वर्तते। 900 कोटि रूप्यकाणां प्रणिविकल्पनायां 15,200 कोटि रूप्यकाणां देयकार्पणं प्रवृत्तं। केचन पद्धत्यः एतावता प्रारब्धा नास्ति।
तद्देशनिर्वाचनस्य सम्मर्दकाले देयकानां समर्पणाय विलम्बो जातः इति विशदयति विविधक्षेत्राणि। अनेकवारं देयकानां समर्पणाय परिपृच्छत् नबार्ड। साहचर्ये अस्मिन् सर्वकाराय नबार्ड पत्रं प्रैषयत्। वार्तादलं जनम्। प्रमुख परिस्थितिशास्त्रज्ञः डॉक्टर माधव गाडगिल पञ्चत्वमुपगतः। वार्धक्यसहजरोगाणां हेतुना भवति भौतिकान्त्यं। प्रयागे स्वास्थ्यकेन्द्रे चिकित्सायामासीत्। पश्चिमघट्टसंरक्षणस्य मुखमासीत् श्री गाडगिल। भौतिकसंस्कारं सायंकाले पुणे नवीपेट् वैकुण्ठश्मशाने भवति। पश्चिमघट्टस्य नाशनम् अनेकवारं दर्शितः परिस्थितिशास्त्रकारः। परिहासं कृतवन्तः दुरन्तमुखे सादरं संसरद अस्य वाणी। किन्तु निदेशानां विगणना हेतुना विनष्टभूता अनेकानां प्राणाः च। जानीमः को वा स्यात् माधव गाडगिल। हार्वर्ड तथा इंडियन इंस्टीट्यूट ऑफ साइंस मध्ये च अध्यापकवृत्तिसहितम् आसीत् गाडगिलस्य पारिस्थितिकजीवनं प्रारब्धम्। अनेकानां परिस्थितिगवेषणानां नेतृत्वं निर्वहत् महाशयः। 1920 वर्षे गाडगिल अध्यक्षभूत पश्चिमघट्टसंरक्षणविदग्धसमिति प्रतिवेदनं समर्पयत्। शीर्षन्यायालयनिदेशानुसारं रूपीकृता समिति समग्रनिदेशाः समर्पयन्। खननं वनमेखलायां पारिस्थितिकविरुद्धप्रवर्तनानि च निवारणीयाः। पश्चिमघट्टगिरिशृङ्गानां सामान्यस्वभावम् अवबोधं कृत्वा सक्षमप्रयत्नाः कुर्यात्। 60% वनविस्तृति संरक्षणीयमिति च प्रतिवेदनं निरदिशत्। परिस्थितिलोलमेखलासु प्लान्टेशन् प्रवृत्तयः सृजन् पारिस्थितिक आघातं चर्चा जाता। अतिरूक्षविमर्शनाय विधेयो जातः श्री गाडगिल। पश्चिमघट्टस्य उन्मूलनम् अविलम्बं प्रत्यक्षीभूतं भवति ख्यापितः गाडगिल समस्यायाः रुक्षता अभिज्ञेयुः इति प्रावोचत्। 1918 प्रवृत्तजलप्लवः गाडगिलस्य पूर्वसूचनायाः गभीरतां कैरलीयकान् सम्पाठयत्। गाडगिल समिति अङ्कनं कृताः प्रदेशाः सर्वेपि प्रलयप्रवाहे धूलिसात्कृताः अभवन्। पश्चिमघट्टसंरक्षण अथॉरिटी इति आशयं महाशयस्य प्रजातन्त्रबोधं स्पष्टयति। प्रतिमेखलायाः पञ्चायत् प्रतिनिध्याः संसत्सभाङ्गपर्यन्ताः समायोजित विशालसुविधां विभावयत् गाडगिल। वनावकाश संरक्षण नियमानुसारं भावना सम्पन्नाः प्रकल्पनाः योजनीयाः सन्तीति अयं निरदिशत्। गजपथविषये प्रवृत्त प्रथमगवेषणम् अस्य आसीत्। वनमत्तेभानां सञ्चारपथम् अनिश्य वनं प्रविष्टस्य अस्य पूर्वसूचनानाम् अवगणनायाः साक्षात् दृश्यानि सन्ति। विनाशिताः गजानाम् आवासव्यवस्थाः तथा मानवानां वाससुविधासु अतिक्रमं कुर्वन्तः वनगजाः च मानवकुलस्य कालं यावत् संस्मरणीयं नाम भवति डॉक्टर माधव गाडगिल। वार्तादलं जनम्। शास्त्रयुक्तिसहितं प्रजातन्त्रबोधाधिष्ठितं परिस्थितिवीक्षणमासीत् माधव गाडगिल उपस्थापयत्। पश्चिमघट्टसंरक्षणविदग्धसमित्याः प्रतिवेदनम् अभिज्ञानस्य अस्य प्रमाणांशः भवति। 1920 वर्षस्य भूस्खलनं जलप्लवं च पूर्वमेव सूचितः परिस्थितिशास्त्रकारः दुरन्तमुखे केरलं प्रत्यभिज्ञानात्। हार्वर्ड तथा इंडियन इंस्टीट्यूट ऑफ साइंस मध्ये च अध्यापकवृत्तिसहितम् आसीत् गाडगिलस्य पारिस्थितिकजीवनं प्रारब्धम्। अनेकानां परिस्थितिगवेषणानां नेतृत्वं निर्वहत् महाशयः। 1920 वर्षे गाडगिल अध्यक्षभूत पश्चिमघट्टसंरक्षणविदग्धसमिति प्रतिवेदनं समर्पयत्। शीर्षन्यायालयनिदेशानुसारं रूपीकृता समिति समग्रनिदेशाः समर्पयन्। खननं वनमेखलायां पारिस्थितिकविरुद्धप्रवर्तनानि च निवारणीयाः। पश्चिमघट्टगिरिशृङ्गानां सामान्यस्वभावम् अवबोधं कृत्वा सक्षमप्रयत्नाः कुर्यात्। 60% वनविस्तृति संरक्षणीयमिति च प्रतिवेदनं निरदिशत्। परिस्थितिलोलमेखलासु प्लान्टेशन् प्रवृत्तयः सृजन् पारिस्थितिक आघातं चर्चा जाता। अतिरूक्षविमर्शनाय विधेयो जातः श्री गाडगिल। पश्चिमघट्टस्य उन्मूलनम् अविलम्बं प्रत्यक्षीभूतं भवतीति ख्यापितः गाडगिल समस्यायाः रुक्षता अभिज्ञेयुः इति प्रावोचत्। 1918 प्रवृत्तजलप्लवः गाडगिलस्य पूर्वसूचनायाः गभीरतां कैरलीयकान् सम्पाठयत्। गाडगिल समिति अङ्कनं कृताः प्रदेशाः सर्वेपि प्रलयप्रवाहे धूलिसात्कृताः अभवन्।
पश्चिमघट्टसंरक्षण अथॉरिटी इति आशयं महाशयस्य प्रजातन्त्रबोधं स्पष्टयति। प्रतिमेखलायाः पञ्चायत् प्रतिनिध्याः संसत्सभाङ्गपर्यन्ताः समायोजितविशालसुविधां विभावयत् गाड्गिल्। वनावकाश संरक्षण नियमानुसारं भावनासम्पन्नाः प्रकल्पनाः योजनीयाः सन्तीति अयं निरदिशत्। गजपथविषये प्रवृत्तप्रथमगवेषणम् अस्य आसीत्। वनमत्तेभानां सञ्चारपथम् अनिश्य वनं प्रविष्टस्य अस्य पूर्वसूचनानाम् अवगणनायाः साक्षात् दृश्यानि सन्ति। विनाशिताः गजानाम् आवासव्यवस्थाः तथा मानवानां वाससुविधासु अतिक्रमं कुर्वन्तः वनगजाः च मानवकुलस्य कालं यावत् संस्मरणीयं नाम भवति। डॉक्टर माधव गाड्गिल्। वार्तादलं जनम्। वार्ता संस्कृतमत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।